नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति द्वितीय अध्यायात् समुद्धृतः 36तमः श्लोकः अत्राहं पठामि। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। अथ श्लोकस्य पदच्छेदः। अवाच्यवादाञ्च बहून् वदिष्यन्ति तव अहिताः निन्दन्तः तव सामर्थ्यं ततः दुःखकरं नु किम्। अनन्तरं श्लोकस्य अस्य अन्वयः। तव अहिताः तव सामर्थ्यं निन्दतः बहून् अवाच्यवादाञ्च वदिष्यन्ति ततः दुःखतरं किं नु। अनन्तरं श्लोकस्य सारांशस्य अहं पठामि। भगवान् कृष्णः इत्थम् उपदेशरूपेण सन्देशं ददाति। भो अर्जुन, शत्रुणः तव युद्धवीर्यं सामर्थ्यं च निन्दयन्तः सन् त्वां विरुद्ध्य अवाच्यवादान् वदिष्यन्ति तस्मादुपरि दुःखतरं किं भविष्यति। धन्यवादः।